ऋषिः अनुष्टुप् छन्दः केतुर्देवता मम केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभः द्विभुजं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः बाहू पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः सिंहासनं कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः पातु पादौ च मे रौद्रः सर्वागं रविमर्दकः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशः स्यात् सत्यमेतन्न संशयः।